अथाष्टषष्टितमः सर्गः। रामः प्रेक्ष्यतु तम् गृध्रम् भुवि रौद्रेण पातितम् सौमित्रिम् मित्रसम्पन्नमिदम् वचनमब्रवीत्। ममायम् नूनमर्थेषु यतमानो विहङ्गमः राक्षसेन हतः सङ्ख्ये प्राणांस्त्यजति मत्कृते। अतिखिन्नः शरीरेऽस्मिन् प्राणो लक्ष्मण विद्यते तथा स्वरविहीनोऽयम् विक्लवम् समुदीक्षते। जटायो यदि शक्नोषि वाक्यम् व्याहरितुम् पुनः सीतामाख्याहि भद्रम् ते वधमाख्याहि चात्मनः। किन्निमित्तो जहारार्याम् रावणस्तस्य किम् मया अपराधम् तु यम् दृष्ट्वा रावणेन हृता प्रिया। कथम् तच्चन्द्रसङ्काशम् मुखमासीन्मनोहरम् सीतया कानि चोक्तानि तस्मिन् काले द्विजोत्तमा। कथम् वीर्यः कथम् रूपः किम् कर्मा स च राक्षसः क्व चास्य भवनम् तात ब्रूहि मे परिपृच्छतः। तमुद्वीक्ष्य स धर्मात्मा विलपन्तमनाथवत् वाचा विक्लवया राममिदम् वचनमब्रवीत्। साहृता राक्षसेन्द्रेण रावणेन दुरात्मना मायामास्थाय विपुलाम् वातदुर्दिनसङ्कुलाम्। परिक्लान्तस्य मेतातपक्षौ छित्त्वा निशाचरः सीतामादाय वैदेहीम् प्रयातो दक्षिणामुखः। उपरुध्यन्ति मे प्राणा दृष्टिर्भ्रमति राघव पश्यामि वृक्षान् सौवर्णानुशीरकृतमूर्धजान् येन याति मुहूर्तेन सीतामादाय रावणः। विप्रणष्टम् धनम् क्षिप्रम् तत्स्वामी प्रतिपद्यते बिन्दो नाम मुहूर्तोऽसौ न च काकुत्स्थसो बुधत्। त्वत्प्रियाम् जानकीम् हृत्वा रावणो राक्षसेश्वरः झषवद्बडिशम् गृह्य क्षिप्रमेव विनश्यति। न च त्वया व्यथा कार्या जनकस्य सुताम् प्रति वैदेह्यारंस्यसे क्षिप्रम् हत्वा तम् रणमूर्धनि। असम्मूढस्य गृध्रस्य रामम् प्रत्यनुभाषतः आस्यात् शुश्रावरुधिरम् म्रियमाणस्य सामिषम्। पुत्रो विश्रवसः साक्षात् भ्राता वैश्रवणस्य च इत्युक्त्वा दुर्लभान् प्राणान् मुमोच पतगेश्वरः। ब्रूहि ब्रूहीति रामस्य ब्रुवाणस्य कृताञ्जलेः त्यक्त्वा शरीरम् गृध्रस्य प्राणा जग्मुर्विहायसम्। स निक्षिप्य शिरौ भूमौ प्रसार्य चरणौ तथा विक्षिप्य च शरीरम् स्वम् पपात धरणीतले। तम् गृध्रम् प्रेक्ष्य ताम् राक्षम् गता सुमचलोपमम्। रामः सुबहुभिर्दुःखैर्दीनः सौमित्रिमब्रवीत्। बहूनि रक्षसाम् वासे वर्षाणि वसता सुखम् अनेन दण्डकारण्ये विशीर्णमिह पक्षिणा। अनेकवार्षिको यस्तु चिरकालसमुत्थितः सोऽयमद्य हतः शेते कालो हि दुरतिक्रमः। पश्य लक्ष्मणगृध्रोऽयमुपकारी हतश्च मे सीतामभ्यवपन्नो हि रावणेन बलीयसा। गृध्रराज्यम् परित्यज्य पितृपैतामहम् महत् मम हेतोरयम् प्राणान् मुमोच पतगेश्वरः। सर्वत्र खलु दृश्यन्ते साधवो धर्मचारिणः शूराः शरण्याः सौमित्रे तिर्यज्ञो निगतेष्वपि। सीताहरणजम् दुःखम् न मे सौम्य तथा गतम् यथा विनाशो गृध्रस्य मत्कृते च परम् तप। राजा दशरथः श्रीमान् यथा मम महायशाः पूजनीयश्च मान्यश्च तथायम् पतगेश्वरः। सौमित्रे हरकाष्ठानि निर्मथिष्यामि पावकम् गृध्रराजम् दिधक्ष्यामि मत्कृते निधनम् गतम्। नाथम् पतगलोकस्य चितिमारोपयाम्यहम् इमम् धक्ष्यामि सौमित्रे हतम् रौद्रेण रक्षसा। यागतिर्यज्ञशीलानामाहिताग्नेश्च यागतिः अपरावर्तिनाम् याच भूमिप्रदायिनाम्। मया त्वम् समनुज्ञातो गच्छ लोकाननुत्तमान्। गृध्रराजमहासत्त्वसंस्कृतश्च मया व्रज
एवमुक्त्वा चिताम् दीप्तामारोप्य पतगेश्वरम् ददाह रामो धर्मात्मा स्वबन्धुमिव दुःखितः रामोऽथ सह सौमित्रिर्वनम् गत्वा सवीर्यवान् स्थूलान् हत्वा महारोहीननुतस्तारतम् द्विजम् रोहि मांसानि चोद्धृत्य पेशीकृत्वा महायशाः शकुनाय ददौ रामो रम्ये हरितशाद्वले यत्तत्प्रेतस्य मर्त्यस्य कथयन्ति द्विजातयः तत्स्वर्गगमनम् पित्र्यम् तस्य रामो जजापः ततो गोदावरीम् गत्वा नदीम् नरवरात्मजौ उदकम् चक्रतुस्तस्मै गृध्रराजाय ताबुभौ शास्त्रदृष्टेन विधिना जलम् गृध्राय राघवौ स्नात्वा तौ गृध्रराजाय उदकम् चक्रतुस्तदा स गृध्रराजः कृतवान् यशस्करम् सुदुष्करम् कर्म रणे निपातितः महर्षिकल्पेन च संस्कृतस्तदा जगाम पुण्याम् गतिमात्मनः शुभाम् कृतोदकौ तावपि पक्षिसत्तमे स्थिराम् च बुद्धिम् प्रणिधाय जग्मतुः प्रवेश्य सीताधिगमे ततो मनोवनम् सुरेन्द्राविव विष्णुवासवौ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 68तमः सर्गः।